श्रीमद्वाल्मीकिरामायणम् अयोध्याकाण्डम् 41 सर्गः। तस्मिन्स्तु पुरुषव्याघ्रे निष्क्रामति कुतकृत अञ्जलौ आर्तशब्दः हि संजज्ञे स्त्रीणामन्तःपुरे महान् अनाथस्य जनस्यास्य दुर्बलस्य तपस्विनः योगतिः शरणं च आसीत्। स नाथः क्वानुगच्छति न क्रुध्यति अभिशस्तः अपि क्रोधनीयानि वर्जयन् क्रुद्धान् प्रसादयन् सर्वान् समदुःख क्व गच्छति। कौसल्यायां महातेजा यथा मातरी वर्तते तथा यो वर्तते अस्मासु महात्मा क्व अनुगच्छति। कैकेय्या क्लिश्यमानेन राज्ञा संचोदितः वनं परित्राता जनस्यास्य जगतः क्व अनुगच्छति। अहो निश्चेतनः राजा जीवलोकस्य संशयं धर्म्यं सत्यव्रतं रामं वनवासे प्रवत्स्यति इति सर्वा महिष्यः ताः विवत्सा इव धेनवः रुदुश्चैव दुःखार्ताः सस्वरं च विचुक्रुषुः। स तमन्तःपुरे घोरम् आर्तशब्दं महीपतिः पुत्रशोकाभिसन्तप्तः श्रुत्वा च आसीत् सुदुःखितः। न अग्निहोत्राणि अहूयन्त न अपचन् गृहमेदिनः अकुर्वन् न प्रजाः कार्यं सूर्यश्च अन्तरदीयत व्यसृजन् कवलान् नागाः गावः वत्सान् न पाययन् पुत्रं प्रथमजं लब्ध्वा जननी न अभ्यनन्दत। त्रिशङ्कुः लोहित अङ्गश्च बृहस्पतिः बुधौ अपि दारुणाः सोममभ्येत्य ग्रहाः सर्वे व्यवस्थिताः। नक्षत्राणि गत अर्चींषि ग्रहाश्च गत तेजसः विशाखाश्च सधूमाश्च नभसि प्रचकाशिरे। कलिका अनिलवेगेन महोदधिः इव उत्थितः रामे वनं प्रव्रजिते नगरं प्रचचाल तत्। दिशः पर्याकुलाः सर्वाः तिमिरेण एव संवृताः न ग्रहः न अपि नक्षत्रं प्रचकाशे न किञ्चन। अकस्मात् नागरः सर्वाः जनाः दैन्यमुपागमत् आहारे वा विहारे वा न कश्चिद् अकरोत्मनः। शोकपर्याय सन्तप्तः सततं दीर्घमुच्छ्वसन् अयोध्यायां जनः सर्वः चुक्रोश जगतीपतिं बाष्पर्याकुलमुखः राजमार्गगतः जनः न हृष्टः लभ्यते कश्चित् सर्वः शोकपरायणः। न वाति पवनः शीतः न शशि सौम्यदर्शनः न सूर्यः तपते लोकं सर्वं पर्याकुलं जगत्। अनर्तिनः सुताः स्त्रीणां भ्रातरस्तथा सर्वे सर्वं परित्यज्य राममेव अविचिन्तयन् ये तु रामस्य सुहृदः सर्वे ते मूढचेतसः शोकभारेण च आक्रान्ताः शयनं नैव भेजिरे। ततस्तु अयोध्यारहिता स महात्मना पुरन्दरेण एव मही सपर्वता चचालघोरं भयशोकदीपिता स नागयोधा अश्वगणाः ननाद च। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 41 सर्गः। सीतारामाभ्यां नमः। 42 सर्गः। यावत् निर्यतः तस्य रजोरूपम् अदृश्यत न एव इक्ष्वाकुवरः तावत् सञ्जहार आत्मचक्षुषी। यावद् राजा विप्रियं पुत्रं पश्यति अत्यन्तधार्मिकं तावद्व्यवर्धत इव अस्य धरण्यां पुत्रदर्शने न पश्यति रजोऽप्यस्य। यदा रामस्य भूमिपः तदा आर्तश्च विषण्णश्च पपात धरणीतले तस्य दक्षिणम् अन्वगात् कौसल्या बाहुम् अङ्गना परं च अस्य अन्वगात् पार्श्वं कैकेयी सा सुमध्यमा तां नयेन च सम्पन्नः धर्मेण विनयेन च। उवाच राजा कैकेयीं समीक्ष्य व्यथित इन्द्रियः कैकेयी मामक अङ्गानि मा स्पृक्षीः पापनिश्चये न हि त्वां द्रष्टुमिच्छामि न भार्या न च बान्धवी ये च त्वामनुजीवन्ति न अहं तेषां न ते मम केवल अर्थपरां हि त्वां त्यक्तधर्मां त्यजामि अहम् अगृह्णां यच्छते पाणिम् अग्निं पर्यणयं च यत् अनुजानामि तत्सर्वम् अस्मिन् लोके परत्र च।
चेत् प्रतीतः स्यात् राज्यं प्राप्य एतद् अव्ययं यन्मे स दद्यात् पितृर्थं मां दत्तम् आगमत् तद्दत्तम् आगमत् अथ रेणुसमुद्वस्थं समुत्थाप्य नराधिपं न्यवर्तत तथा देवी कौसल्या शोककर्षिता हत्वा इव ब्राह्मणं कामान्त स्पृष्ट्वा अग्निम् इव पाणिना अन्वतप्यत धर्मात्मा पुत्रं सञ्चिन्त्य राघवं निवृत्य एव सीदतो रथवर्त्मसु राज्ञः न अतिबभौ रूपं ग्रस्तस्य अंशुमतः यथा विललाप च दुःखार्तः प्रियं पुत्रम् अनुस्मरन् नगरान्तम् अनुप्राप्तं बुद्ध्वा पुत्रमत अब्रवीत् वाहनानां च मुख्यानां वहतां तं मम आत्मजं पदानि पति दृश्यन्ते स महात्मा न दृश्यते यः सुखेन उपदानेषु शेते चन्दनरूषितः विद्यमानः महा अर्हाभिः स्त्रीभिः मम सुतोत्तमः स नूनं क्वचिद् एव अद्य वृक्षमूलम् उपाश्रितः काष्ठं वा यदि वा अश्मानम् उपदाय शयिष्यते उत्तास्यति च मेदिन्याः कृपणः पांसुगुण्टितः विनिश्वसन् प्रस्रवणात् करेणूनाम् इव ऋषभः द्रक्ष्यन्ति नूनं पुरुषा दीर्घबाहुं वनेचराः रामम् उत्थाय गच्छन्तं लोकनाथम् अनाथवत् सा नूनं जनकस्य इष्टा सुता सुख सदा उचिता कण्टक आक्रमणक्लान्ता वनम् अद्य गमिष्यति अनभिज्ञावनानां सा नूनं भयम् उपैष्यति श्वपदान अर्दितं श्रुत्वा गम्भीरं रोमहर्षणं सकामा भव कैकेयी विधवा राज्यम् आवस न हि तं पुरुषव्याघ्रं विना जीवितुमुत्सहे इत्येवं विलपन् राजा जनौगेन अभिसंवृतः उपस्नात इव अरिष्टं प्रविवेश गृहोत्तमं शून्यचत्वरवेश्मान्तं संवृत आपणवेदिकां क्लान्तदुर्बलदुःखार्तां न अत्याकीर्ण महापतां तामवेक्ष्य पुरीं सर्वां राममेव अनुचिन्तयन् विलपन् प्राविशत् राजा गृहं सूर्यमिव अम्बुदं महाह्रदमिव अक्षोभ्यं सुपर्णेन हृत उरगं रामेण रहितं वेश्म वैदेह्याः लक्ष्मणेन च अथ गद्गदशब्दस्तु विलपन् वसुधाधिपः उवाच मृदुमन्दार्तं वचनं दीनम् अस्वरं कौसल्याया गृहं शीघ्रं राममातुः नयन्तु मां न हि अन्यत्र मम आश्वासः हृदयस्य भविष्यति इति ब्रुवन्तं राजानम् अनयन् द्वारदर्शिनः कौसल्यायाः गृहं तत्र न्यवेश्यथ विनीतवत् ततः तत्र प्रविष्टस्य कौसल्यायाः निवेशनम् अधिरुह्य अपि शयनं बभूव लुलितं मनः पुत्रद्वयविहीनं च स्नुषया च विवर्जितम् अपश्यद्भवनं राजा नक्षचन्द्रमिव अम्बरं तच्च दृष्ट्वा महाराजः भुजम् उद्यम्य वीर्यवान् उच्चैस्वरेण प्राक्रोश्यत् हा राम विजहासीनौ सुखिता बत तं कालं जीविष्यन्ति नरोत्तमाः परिष्वज्यन्तः ये रामं द्रक्ष्यन्ति पुनरागतम् अथ रात्र्यां प्रपन्नायां कालरात्र्याम् इव आत्मनः अर्धरात्रे दशरथः कौसल्यामिदमब्रवीत् न त्वां पश्यामि कौसल्ये साधु मां पाणिना स्पृश रामं मे अनुगता दृष्टिः अद्यापि न निवर्तते तं राममेव चिन्तयन्तं समीच्य देवी शयने नरेन्द्रम् उपविश्य अधिकम् आर्तरूप विनिश्वसन्तं विललापकृश्रम् इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 24 सर्गः
सीतारामाभ्यां नमः। 44 सर्गः। ततः समीड्य शयने सन्नं शोकेन पार्थिवं कौसल्यापुत्रशोकार्ता तमुवाच महीपतिं राघवेन रथशार्दूले विषं मुक्त्वा अहिजिह्मगा विचरिष्यति कैकेयी निर्मुक्ता इव हि पन्नगी विवास्य रामं सुभगालब्धकामा समाहिता त्रासयिष्यति मां भूयः दुष्ट अहिरिव वेश्मनि अथ अस्मिन् नगरे रामः चरन् वैक्ष्यं गृहे वसेत् कामकारः वरं दातुमपि दासं मम आत्मजं पातयित्वा तु कैकेय्या रामं स्थानात् यथा इष्टतः प्रविद्धः रक्षसां भागः पर्वणिव आहित अग्निना नागराज गतिः वीरः महाबाहुः धनुर्धरः वनम् आविशते नूनं सवार्यः स लक्ष्मणः वने तु अदृष्टदुःखानां कैकेयी अनुमते त्वया त्यक्तानां वनवासाय का अन्या अवस्था भविष्यति ते रत्नहीनाः तरुणाः फलकाले विवासिताः कथं वत्स्यन्ति कृपणाः फलमूलैः कृताशनाः अपि इदानीं सकालः स्यात् मम शोकक्षयः शिवः सखभार्यं सखभ्रात्रा पश्येयम् इह राघवम् श्रुत्वा एव उपस्थितौ वीरौ कदा अयोध्या भविष्यति यशस्विनी हृष्टजना सुउच्छ्रितध्वजमालिनी कदा प्रेक्ष्य नरव्याघ्रौ अरण्यात् पुनरागतौ भविष्यति पुरी हृष्टा समुद्र इव पर्वणि कदा अयोध्या महाबाहुः पुरीं वीरः प्रवेक्ष्यति पुरस्कृत्य रथे सीतां वृषभौ गोवधूमिव कदा प्राणिसहस्राणि राजमार्गे मम आत्मजौ लाजैः अवकरिष्यन्ति प्रविशन्तौ अरिन्दमौ प्रविशन्तौ कदा अयोध्यां द्रक्ष्यामि शुभकुण्डलौ उदग्र आयुधनिस्त्रिंशौ सशृङ्गौ इव पर्वतौ कदा सुमनसः कन्याः द्विजातीनां फलानि च प्रदिशन्त्यः पुरीं हृष्टाः करिष्यन्ति प्रदक्षिणं कदा परिणतः बुद्ध्या वयसा च अमरप्रभाः अभ्युपैष्यति धर्मात्मा सुवर्ष इव लालयन् निस्संशयं मया मन्ये पुरा वीरकदर्यया पातु कामेषु वत्सेषु मातॄणां शातिताः स्तनाः साहं गौरिवसिंहेन विवत्सा वत्सला कृता कैकेय्या पुरुषव्याघ्र बालवत्सा इव गौहुबलात् न हि तावद्गुणैः जुष्टं सर्वशास्त्रविशारदम् एकपुत्रा विना पुत्रम् अहं जीवितुमुत्सहे न हि मे जीविते किञ्चित् सामर्थ्यम् इह कल्प्यते अपश्यन्त्याः प्रियं पुत्रं लक्ष्मणं च महाबलम् अयं हि मां दीपयते अद्य वह्निः तनूजः शोकप्रभवः महा अहितः महीं इमां रश्मिभिः उत्तमप्रभः यथा निदागे भगवान् दिवाकरः। इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 43 सर्गः। सीतारामाभ्यां नमः। 44 सर्गः। विलपन्तीं तथा तां तु कौसल्यां प्रमदोत्तमाम् इदं धर्मे स्थिता धर्म्यं सुमित्रा वाक्यमब्रवीत् तव आर्ये सद्गुणैः युक्तः स पुत्रः पुरुषोत्तमः किं ते विलपितेन एवं कृपणं रुदितेन वा यस्त्वया आर्ये गतः पुत्रः त्यक्त्वा राज्यं महाबलः साधु कुर्वन् महात्मानं पितरं सत्यवादिनं शिष्टैः आचरिते सम्यक् शश्वत्प्रेत्य फल उदये रामः धर्मे स्थितः श्रेष्ठः न स शोच्यः कदाचन वर्तते च उत्तमां वृत्तिं लक्ष्मणः अस्मिन् सदा अनघः दयावान् सर्वभूतेषु लाभः तस्य महात्मनः अरण्यवासे यद्दुःखं जानन्ति एव सुकोचिता अनुगच्छति वैदेही धर्मात्मानं तव आत्मजं कीर्तिभूतां पताकां यः लोके भ्रमयति प्रभुः धर्मः सत्यव्रतपरः किं न प्राप्तः तव आत्मजः व्यक्तं रामस्य विज्ञाय शौचं माहात्म्यम् उत्तमं न गात्रम् अंशुभिः सूर्यः सन्तापयितुमर्हति शिवः सर्वेषु कालेषु काननेभ्यः विनिसृतः राघवं युक्तशीतोष्णः सेविष्यति सुख अनिलः शयानम् अनगं रात्रौ पितेव अभिपरिष्वजन् धर्मज्ञः संस्पृशन् शीतचन्द्रमा आह्लादयिष्यति ददौ च अस्त्राणि दिव्यानि यस्मै ब्रह्मा महा ओजसे दानवेन्द्रं हतं दृष्ट्वा तिमिध्वजसुतं रणे स शूरः पुरुषव्याघ्रः स्वबाहुबलमाश्रितः असन्त्रस्तः हि अरण्ये असौ वेश्मनीव निवत्स्यते यस्य
ईशुपथम् आसाद्य विनाशं यान्ति शत्रवः कथं न पृथिवी तस्य शासने स्थातुमर्हति या श्रीः शौर्यं च रामस्य या च कल्याणसत्त्वता निवृत्त अरण्यवासः स्वं क्षिप्रं राज्यम् अवाप्स्यति सूर्यस्य अपि भवेत् सूर्यः हि अग्नेः अग्निः प्रभुः श्रियः श्रीश्च भवेत् अग्र्या कीर्त्याः कीर्तिः क्षमा दैवतं देवतानां च भूतानां भूतसत्तमः तस्य के हि अगुणाः देवी वने वापि अथवा पुरे पृथिव्या सह वैदेह्याः श्रिया च पुरुषर्षभः क्षिप्रं तिसृभिः एताभिः सह रामः अभिषेच्यते दुःखजं विसृजति अश्रु निष्क्रामन्तम् उदीच्य यम् अयोध्यायां जनः सर्वः शोकवेगसमाहतः कुशच्छीरधरं वीरं गच्छन्तम् अपराजितं सीता इव अनुगता लक्ष्मीः तस्य किं नाम दुर्लभं धनुः ग्रहवरः यस्य बाणखड्ग अस्त्रभूत स्वयं लक्ष्मणः व्रजति हि अग्रे तस्य किं नाम दुर्लभं निवृत्तमनभासं तं द्रष्टा असि पुनरागतं जहि शोकं च मोहं च देवी सत्यं ब्रवीमि ते शिरसा चरणौ एतौ वन्दमानम् अनिन्दिते पुनर्द्रक्ष्यसि कल्याणी पुत्रं चन्द्रम् इव उदितं पुनः प्रविष्टं दृष्ट्वा तम् अभिषिक्तं महाश्रयं उत्सृष्यन्ति नेत्राभ्यां शीघ्रम् आनन्दजं जलं मा शोकः देवी दुःखं वा न रामे दृश्यते अशिवं क्षिप्रं द्रक्ष्यसि पुत्रं त्वं स सीतं सह लक्ष्मणं त्वया अशेषः जनश्च अयं सम आश्वास्यः यतो अनगे किम् इदानीम् इदं देवी करोषि हृदि विक्लवं न अर्हा त्वं शोचितुं देवी यस्य आस्ते राघवः सुतः न हि रामात् परो लोके विद्यते सत्पथे स्थितः अभिवादयमानं तं दृष्ट्वा स सुहृदं सुतं मुदाश्रु मोक्ष्यसे क्षिप्रं मेघरेखा इव वार्षिकी पुत्रस्ते वरदः क्षिप्रम् अयोध्यां पुनरागतः कराभ्यां मृदुपीनाभ्यां चरणौ पीडयिष्यति अभिवाद्य नमस्यन्तं शूरं स सुहृदं सुतं सुधा आश्रवैः प्रोच्यसे पुत्रं मेघराजिः इव अचलम् आश्वासयन्ति विविधैश्च वाक्यैः वाक्योपचारे कुशला अनवद्या रामस्य तां मातरमेव मुक्त्वा देवी सुमित्रा विरराम रामा निशम्य तल्लक्षणम् मातृवाक्यं रामस्य मातुः नरदेवपत्न्याः सद्यः शरीरे विननाशशोकः शरद्गतः मेघः इव अल्पतोयः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे चत्वारिंशः सर्गः। सीतारामाभ्यां नमः। पञ्चचत्वारिंशः सर्गः। अनुरक्ताः महात्मानं रामं सत्यपराक्रमम् अनुजग्मुः प्रयान्तं तं वनवासाय मानवाः निवर्तिते अतीव बलात् सुहृद्धर्मेण राजनि नैव ते संयवर्तन्त रामस्य अनुगता रथम् अयोध्यानिलयानां हि पुरुषाणां महायशाः बभूव गुणसम्पन्नः पूर्णचन्द्र इव प्रियः स याच्यमानः काकुत्स्थः ताभिः प्रकृतिभिः तदा कुर्वाणः पितरं सत्यं वनमेव अन्वपद्यत अवेचमानः सस्नेहं चक्षुषापि बन्निव उवाच रामः सस्नेहं ताः प्रजाः स्वाहा प्रजा इव या प्रीतिः बहुमानश्च मयि अयोध्यनिवासिनां मत्प्रियार्थं विशेषेण भरते सा विधीयता स हि कल्याणचारित्रः कैकेयानन्दवर्धनः करिष्यति यथावत्वः प्रियाणि च हितानि च ज्ञानवृद्धः वयोबालः
मृदु वीर्य गुण अन्वितः अनुरूपः स वः भर्ता भविष्यति भयापहः स हि राजगुणैः युक्तः युवराजः समीक्षितः अपि चापि मया शिष्टैः कार्यं वः भर्तृशासनं न सन्तप्येत् यथा च असौ वनवासं गते मयि महाराजः तथा कार्यः मम प्रियचिकीर्षया यथा यथा दाशरथिः धर्ममेव आश्रितः भवेत् तथा तथा प्रकृतयः रामं पतिम् अकामयन् बाष्पेण पिहितं दीनं रामः सौमित्रिणा सह चकर्ष इव गुणैः बद्धं जनं पुरनिवासिनं ते द्विजाः त्रिविधं वृद्धाः ज्ञानेन वयसा ओजसा वयप्रकम्पशिरसः दूरात् ऊचुः इदं वचः वहन्तः जवना रामं भो जात्याः तुरङ्गमाः निवर्तध्वं न गन्तव्यं हिता भवत भर्तरि कर्णवन्तीः भूतानि विशेषेण तुरङ्गमाः यूयं तस्मात् निवर्तध्वं याचनां प्रतिवेदिताः धर्मतः च विशुद्धात्मा वीरः शुभदृढव्रतः उपवाह्यस्तु वः भर्ता न अपवाह्यः पुरात्वनम् एवमार्तः प्रलापांस्तान् वृद्धान् प्रलपतो द्विजान् अवेक्ष्य सहसा रामः रथादवततारः पद्भ्यामेव जगामत स सीतः सह लक्ष्मणः सन्निकृष्टपदन्यासः रामः वनपरायणः द्विजातीन् हि पदातीन् स्तान् रामश्चारित्रवत्सलः न शशाक घृणा चक्षुः परिमोक्तिं रथेन सह गच्छन्तमेव तं दृष्ट्वा रामं सम्भ्रान्तमानसाः ऊचुः परमसन्तप्ताः रामं वाक्यमिदं द्विजाः ब्राह्मण्यं कृष्णमेतत् त्वां ब्रह्मण्यम् अनुगच्छति द्विजस्कन्धादिरूढाः त्वाम् अग्रयः अपि अनुयान्तु अमी वाजपेय समुत्थानि छत्राणि एतानि पश्यनः पृष्ठतः अनुप्रयातानि मेघानिव जल अत्यये अनवाप्त आतपत्रस्य रश्मिसन्तापितस्य च ते येभिः छायां करिष्यामः स्वैः छत्रैः वाजपेयकैः याहीनः सततं बुद्धिः वेदमन्त्र अनुसारिणी त्वत्कृते सा कृता वत्स वनवास अनुसारिणी हृदयेषु अवतिष्ठन्ते वेदाः ये नः परं धनं पत्स्यन्ति अपि गृहेषु एव धाराश्चारित्ररक्षिताः पुनः न निश्चयः कार्यः त्वद्गतौ सुकृतामतिः त्वयि धर्मव्यपेक्षेतु किं स्यात् धर्मपते स्थितम् याचितः नः निर्निवर्तस्व हंसशुक्लशिरोरुहैः शिरोभिः निवृत्त आचारः महीपतनपांसुलैः बहूनां वितता यज्ञाः द्विजानां य इह आगताः तेषां समाप्तिः आयत्था तव वत्स निवर्तने भक्तिमन्ति इह भूतानि जङ्गम अजङ्गमानि च याचमानेषु तेषु त्वं भक्तिं भक्तेषु दर्शय अनुगन्तुम् अशक्ताः त्वां मूलैः उद्धत वेगिनः उन्नता वायुवेगेन विक्रोशन्तीव पादपाः निश्चेष्ट आहारसञ्चाराः वृक्षैकस्थाननिश्चिताः पक्षिणो अपि प्रयाचन्ते सर्वभूतानुकम्पिनम् एवं विक्रोशतां तेषां द्विजातीनां निवर्तने ददृशे दमसा तत्र वारयन्तीव राघवं ततः सुमित्रो अपि रथाद्विमुच्य श्रान्तान् हयान् सम्परिवर्त्य शीघ्रं पीत उदकान् तोय परिप्लुत अङ्गात् अचारयत् वै तं तमसा विदूरे। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 45 सर्गः। सीतारामाभ्यां नमः। 44 सर्गः। ततस्तु तमसा तीरं रम्यमाश्रित्य राघवः सीतामुद्वीच्य सौमित्रिम् इदं वचनमब्रवीत् इयम् अद्य निशा पूर्वा सौमित्रे प्रहिता वनं वनवासस्य भद्रं ते न च उत्कण्ठितुमर्हसि पश्य शून्यानि अरण्यानि रुदन्तीव समन्ततः यथा निलयम् आयद्भिः निलीनानि मृगद्विजैः
अद्य अयोध्या तु नगरी राजधानी पितुर्मम सस्त्री पुंसा गतान् अस्मान् शोचिष्यति न संशयः अनुरक्ता हि मनुजा राजानं बहुभिः गुणैः त्वां च मां च नरव्याघ्र शत्रुघ्नभरतौ तथा पितरं च अनुशोचामि मातरं च यशस्विनी अपि न अन्धौ भवेतां नौ रुदन्तौ तौ अभिष्णशः भरतः खलु धर्मात्मा पितरं मातरं च मे धर्मार्थकामसहितैः वाक्यैः आश्वासयिष्यति भरतस्य अनृशंसत्वं सञ्चिन्त्य अहं पुनः न अनुशोचामि पितरं मातरं च महाभुजः त्वया कार्यं नरव्याघ्र माम् अनुव्रजता कृतम् अन्वेष्टव्या हि वैदेह्याः रक्षणार्थं सहायता अद्भिः एव हि सौमित्रे वत्स्यामि अद्य निशाम् इमाम् एतद् हि रोचते मह्यं मन्ये अपि विविधे सति एवमुक्त्वा तु सौमित्रिं सुमन्त्रम् अपि राघवः अप्रमत्तः त्वम् अश्वेषु भव सौम्य इत्युवाचः सः अश्वान् सुमन्त्रः संयम्य सूर्ये अस्तं समुपागते प्रभूत यवसान् कृत्वा बभूव प्रत्यनन्तरः उपास्यतु शिवां सन्ध्यां दृष्ट्वा रात्रिमुपागतां रामस्य शयनं चक्रे सूतः सौमित्रिणा सह तां शय्यां तमसा तीरे वीक्ष्य वृक्षदलैः वृथां रामः सौमित्रिणा सार्धं स भार्यः संविवेशः सभार्यं सम्प्रसुप्तं तु शान्तं सम्प्रेक्ष्य लक्ष्मणः कथयामास सूताय रामस्य विविधान् गुणान् जाग्रतोः एव तां रात्रिं सौमित्रेः उदितः रविः सूतस्य तमसा तीरे रामस्य ब्रुवतो गुणान् गोकुल आकुलतीरायाः तमसाया विदूरतः अवसत् तत्र तां रात्रिं रामः प्रकृतिभिः सह उत्थाय च महातेजाः प्रकृतिः ताः निशाम्य च अब्रवीत् भ्रातरं रामः लक्ष्मणं पुण्यलक्षणम् अस्मद्व्यपेक्षान् सौमित्रे निर्व्यपेक्षान् गृहेषु अपि वृक्षमूलेषु संसक्तान् पश्य लक्ष्मण साम्प्रतं यथा एते नियमं पौराः कुर्वन्ति अस्मद्निवर्तने अपि प्राणान् न्यसिष्यन्ति न तु त्यक्षन्ति निश्चयं यावदेव तु संसुप्ताः तावदेव वयं लघु रथम् आरुह्य गच्छामः पन्थानम् अकुतो भयम् अतो भूयो अपि न इदानीम् इक्ष्वाकु परिवासिनः स्वपेयुः अनुरक्ता मा वृक्षमूलेषु संश्रिताः पौराही आत्मकृतात् दुःखात् विप्रमोच्य नृपात्मजैः न तु खलु आत्मना योज्या दुःखेन पुरवासिनः अब्रवीत् लक्ष्मणः रामं साक्षात् धर्ममिव स्थितं रोचते मे तथा प्राज्ञ क्षिप्रम् आरुह्यताम् इति अतः रामः अब्रवीत् सूतं शीघ्रं संयुज्यतां रथः गमिष्यामि ततो अरण्यं गच्छ शीघ्रम् इतः प्रभो सूतः ततः त्वरितः स्यन्दनं तैः हयोत्तमैः योजयित्वा तु रामस्य प्राञ्जलिः प्रत्यवेदयत् अयं युक्तः महाबाहो रथस्ते रतिनां वर त्वरया आरोह भद्रं ते स सीतः सख लक्ष्मणः तां स्यन्दनमधिष्ठाय राघवः स परिच्छदः शीघ्रगाम् आकुलावर्तां तमसाम् अथरन्नदीं स सन्तीर्य महाबाहुः श्रीमान् शिवम् अकण्टकं प्रापद्यत महामार्गम् अभयं भयदर्शिनां मोहनार्थं तो पौराणां सूतं रामः अब्रवीत् वचः उदङ्मुखः प्रयाहि त्वं रथमारुह्य सारथे मुहूर्तं त्वरितं गत्वा निवर्तय रथं पुनः यथा न विद्युः पौराः मां तथा कुरु समाहितः रामस्य तु वचः श्रुत्वा तथा चक्रे च सारथिः प्रत्यागम्य च रामस्य स्यन्दनं प्रत्यवेदयत् तौ सम्प्रयुक्तं तु रथं समास्थितौ तदा ससीतौ रघुवंशवर्धनो प्रचोदयामास ततस्तुरङ्गमान् स सारथिः येन पथा तपोवनं ततः समास्ताय रथं महारथः ससारथिः दाशरथिः वनं ययौ उदङ्मुखं तं तुरतं चकार प्रयाणमाङ्गल्यनिमित्तदर्शनात् इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 47 सर्गः सीतारामाभ्यां नमः 47 सर्गः
प्रभातायां तु शर्वर्यां पौराः ते राघवं विना शोक उपहत निश्चेष्टाः बभूवुः हतचेतसः शोकजा अश्रुपरिद्यूना वीक्षमाणाः ततस्ततः आलोकमपि रामस्य न पश्यन्ति स्म दुःखिताः ते विषाद आर्तवदनाः रहिताः तेन धीमता कृपणाः करुणाः वाचः वदन्ति स्म मनीषिणः दिगस्तु खलु निद्रां तां यया अपगतचेतसः न अद्य पश्यामहे रामं पृथुरस्कं महाभुजं कथं रामः महाबाहुः स तथा विततक्रियः भक्तं जनम् अभित्यज्य प्रवासं तापसः गतः यो नः सदा पालयति पिता पुत्रानिव उरसान् कथं रघूणां स श्रेष्ठः त्यक्त्वा नः विपिनं गतः इह एव निधनं यामः महाप्रस्थानमेव वा रामेण रहितानां नः किमर्थं जीवितं हितं सन्ति शुष्कानि काष्ठानि प्रभूतानि महान्ति च तैः प्रज्वाल्य चितां सर्वे प्रविशामो अथवा वयं किं वक्ष्यामः महाबाहुः अनसूयः प्रियं वदः नीतः स राघवोः अस्माभिः इति वक्तुं कथं क्षमं सानूनं नगरी दीना दृष्ट्वा अस्मान् राघवं विना भविष्यति निरानन्दा स स्त्री बालवयो अधिका निर्याताः तेन वीरेण सह नित्यं महात्मना विहीनाः तेन च पुनः कथं द्रक्ष्याम तां पुरीम् इतीव बहुधा वाचः बाहुमुद्यम्यते जनाः विलपन्ते स्म दुःखार्ताः हृतवत्सा इव अग्रय गाः ततो मार्गानुसारेण गत्वा किञ्चित् तत्क्षणं मार्गनाशात् विषादेन महतासम् अभिप्लुताः रथमार्ग अनुसारेण निवर्तन्त मनस्विनः किमिदं किं करिष्यामः दैवेन उपहता इति तदा यथा आगतेन एव मार्गेण क्लान्तचेतसः अयोध्याम् अगमन् सर्वे पुरीं व्यथितसज्जनाम् आलोक्य नगरीं तां च क्षय व्याकुलमानसाः आवर्तयन्त ते अश्रूणि नयनैः शोकपीडितैः एषा रामेण नगरी रहिता न अतिशोभते आपगाः गरुडेन इव ह्रदात् उद्धृतपन्नगाः चन्द्रहीनमिव आकाशं तोयहीनमिव अर्णवम् अपश्यन् निगत आनन्दं नगरं ते विचेतसः ते तानि वेश्मानि महादनानि दुःखेन दुःख उपहता विशन्तः नैव प्रजग्मुः स्वजनं परं वा निरीक्ष्यमाणाः प्रविनष्टहर्षाः इत्याशि श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 47 सर्गः सीतारामाभ्यां नमः 48 सर्गः तेषाम् एवं विषण्णानां पीडितानाम् अतीव च बाष्पविप्लुतनेत्राणां स शोकानां मुमूर्षया अभिगम्य निवृत्तानां रामं नगरवासिनाम् उद्घातानीव सत्त्वानि बभूवुः अमनस्विनां स्वं निलयमागम्य पुत्रदारैः समावृताः अश्रूणि मुमुचुः सर्वे बाष्पेन पिहिताननाः न च अहृष्यन् न च अमोदन् वणिजः न प्रसारयन् न च अशोभन्तपण्यानि न अपचन् ग्रहभेदिनः नष्टं दृष्ट्वा न अभ्यनन्दन् विपुलं वा धनागमं पुत्रं प्रथमजं लब्ध्वा जननी न अभ्यनन्दत गृहे गृहे रुदत्यश्च भ्रातरं गृहमागतं भर्तारं गृहमागतं व्यगर्ह्यन्त दुःखार्ताः वाग्भिः तोत्रैरिव द्विपान् किं नो तेषां गृहैः कार्यं किं दारैः किं धनेन वा पुत्रैः वापि सुखैर्वापि येन पश्यन्ति राघवम् एकः सत्पुरुषः लोके लक्ष्मणः सह सीतया यो अनुगच्छति काकुत्स्थं ता रामं परिचरन् वने आपगाः कृतपुण्याः ताः पद्मिन्यः च सरांसि च येषु यास्यति काकुत्स्थः विगाह्य सलिलं शुचि शोभयिष्यन्ति काकुत्स्थम् अटव्यः रम्यकाननाः आपगाश्च महाअनूपाः सानुमन्तश्च पर्वताः काननं वापि शैलं वा यं रामो अनुगमिष्यति प्रिय अतिथिं इव प्राप्तं न येनं शक्ष्यन्ति अनर्चितुं विचित्रकुसुमा पीडा बहु मञ्जरिदारिणः
राघवं दर्शयिष्यन्ति नगाः भ्रमरशालिनः अकाले चापि मुख्यानि पुष्पाणि च फलानि च दर्शयिष्यन्ति अनुक्रोशात् गिरयः राममागतं प्रस्रविष्यन्ति तोयानि विमलानि महीधराः विदर्शयन्तः विविधान् भूयः चित्रांश निर्जरान् पादपाः पर्वत अग्रेषु रमयिष्यन्ति राघवं यत्र रामः भयं न अत्र नास्ति तत्र पराभवः स हि शूरः महाबाहुः पुत्रः दशरथस्य च पुरा भवति नः अदूरात् अनुगच्छाम राघवम् पुरा भवति न अदूरात् अनुगच्छाम राघवम् पादच्छाया सुखं भर्तुः तादृशस्य महात्मनः सहीनाथः जनस्य अस्य स गतिः स परायणं वयं परिचरिष्यामः सीतां यूयं च राघवम् इति पौरस्त्रियः भर्तॄन् दुःखार्ताः तद् अब्रुवन् युष्माकं राघवः अरण्ये योगक्षेमं विधास्यति सीता नारी जनस्य अस्य योगक्षेमं करिष्यति को नु अनेन अप्रतीतेन स उत्कण्ठित जनेन च सम्प्रीयेथ अमनोज्ञेन वासेन हृतचेतसा कैकेय्या यदि चेत् राज्यं स्यात् अधर्म्यम् अनाथवत् न हि नः जीवितेन अर्थः कुतः पुत्रैः कुतो धनैः यया पुत्रश्च भद्रा च त्यक्तौ ऐश्वर्यकारणात् कंस परिहरेत् अन्यं कैकेयी कुलपांसिनी कैकेय्या न वयं राज्ये भृतका हि वसेमहि जीवन्त्या जातु जीवन्त्यः पुत्रैरपि शपामहे या पुत्रं पार्थिवेन्द्रस्य प्रवासयति निर्घृणा कस्तां प्राप्य सुखं जीवेत् अधर्म्यां दुष्टचारिणीम् उपद्रुतम् इदं सर्वम् अनालम्बम् अनायकम् कैकेय्यास्तु कृते सर्वं विनाशम् उपयास्यति न हि प्रव्रजिते रामे जीविष्यति महीपतिः मृते दशरथे व्यक्तं विलोपः तद् अनन्तरं ते विषं पिबत आलोढ्य क्षीणपुण्याः सुदुःखिताः राघवं वा अनुगच्छध्वम् अश्रुतिं वापि गच्छत मिथ्याप्रव्राजितः रामः स भार्यः सह लक्ष्मणः भरते सन्निबद्धाः स्मः सैनिके पशवो यथा पूर्णचन्द्राननः श्यामः गूढजत्रुः अरिन्दमः आजानुबाहुः पद्माक्षः रामो लक्ष्मणपूर्वजः पूर्वाभिभाषी मधुरः सत्यवादी महाबलः सौम्यश्च सर्वलोकस्य चन्द्रवत् प्रियदर्शनः नूनं पुरुषशार्दूलः मत्तमादङ्गविक्रमः शोभयिष्यति अरण्यानि विचरन् स महारथः तास्तथा विलपन्त्यस्तु नगरे नागरस्त्रियः चुक्रुषुः दुःखसन्तप्ताः मृत्योः इव भयागमे इत्येवं विलपन्तीनां स्त्रीणां वेश्मसु राघवं जगाम अस्तं दिनकरः रजनी च अभ्यवर्तत नष्टज्वलनसन्तापाः प्रशान्त अध्याय सत्कथाः तिमिरेण अनुलिप्तेव तदा सा नगरी बभौ उपशान्तवणिक्पण्याः नष्टहर्षाः निराश्रयाः अयोध्यानगरी च आसीत् नष्टतारम् इव अम्बरम् तदा स्त्रियः रामनिमित्तमातुराः यथा सुते भ्रातरी वा विवासिते विलप्य दीनारुरुदुः विचेतसः सुतैर्हि तासाम् अधिको अपि सो अभवत् प्रशान्तगीत उत्सव नृत्यवादनाः विभ्रष्टहर्षाः पिहित आपणोदया तदा हि अयोध्यानगरी बभूव सा महार्णवः संक्षिपत उदको यदा इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 48 सर्गः सीतारामाभ्यां नमः 49 सर्गः रामोऽपि रात्रिशेषेण तेनैव महदन्तरं जगाम पुरुषव्याघ्रः पितुः आज्ञामनुस्मरन् तथैव गच्छतः तस्य अपायाथ रजनी शिवा अपास्यतु शिवां सन्ध्यां विषयान् अत्यगाहत ग्रामान् विकृष्टसीमान्तान् पुष्पितानि वनानि च पश्यन् अतिययौ शीघ्रं शनैः इव हयोत्तमैः शृण्वन् वाचः मनुष्याणां ग्रामसंवासवासिनां
राजानं दिग्दशरथं कामस्य वशमास्थितं हा नृशंस अद्य कैकेयी पापानुबन्धिनी तीक्ष्णा संभिन्नमर्यादा तीक्ष्णकर्मणि वर्तते या पुत्रमीदृशं राज्ञः प्रवासयति धार्मिकं वनवासे महाप्राज्ञं स अनुक्रोशं जितेन्द्रियं कथं नाम महाभागा सीता जनकनन्दिनी सदा सुखेषु अभिरता दुःखानि अनुभविष्यति अहो दशरथः राजा निस्नेहः स्वसुतं प्रति प्रजानाम् अनघं रामं परित्यक्तुं यः इच्छति एतावाचः मनुष्याणां ग्रामसम्भासवासिनां शृण्वन् अतिययौ वीरः कोसलान् कोसलेश्वरः ततो वेदश्रुतिं नाम शिववारिवहां नदीम् उत्तीर्य अभिमुखः प्रायाद् अगस्त्य अध्युषितां दिशं गत्वा तु सुचिरं कालं ततः शीतवहां नदीं गोमतीं गोयुत अनूपाम् अथरत् सागरङ्गमाम् गोमतीं चापि अतिक्रम्य राघवः शीघ्रगैः हयैः मयूरहंसाविरुतां ततार स्यन्दिकां नदीं स महीमनुजा राज्ञा दत्ताम् इक्ष्वाकवे पुरा स्फीतां राष्ट्रवृतां रामः वैदेहीम् अन्वदर्शयत् सूत इत्येव च आभाष्य सारथिं तमभीक्ष्णशः हंसमत्तस्वरः श्रीमान् उवाच पुरुषोत्तमः कदा अहं पुनरागम्य सरैवा पुष्पिते वने मृगयां पर्यटिष्यामि मात्रा पित्रा च सङ्गतः न अत्यर्थम् अभिकाङ्क्षामि मृगयां सरयूवने रतिः हि एषा अतुला लोके राजर्षिगणसम्मता राजर्षीणां हि लोके अस्मिन् रथ्यर्थं मृगयावने काले कृतां ताम् अनुजैः धन्विनाम् अभिकाङ्क्षितां स तम् अध्वानम् ऐक्ष्वाकः सूतं मधुरया गिरा तम् अर्थम् अभिप्रेत्य ययौ वाक्यम् उदीरयन् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 49 सर्गः। सीतारामाभ्यां नमः। 50 सर्गः। विशालान् कोसलान् रम्यान् यात्वा लक्ष्मणपूर्वजः अयोध्याम् उन्मुखः धीमान् प्राञ्जलिः वाक्यमब्रवीत् आपृच्छे त्वां पुरिश्रेष्ठे काकुस्थपरिपालिते दैवतानि च यानि त्वां पालयन्ति आवसन्ति च निवृत्तवनवासः त्वाम् अनृणः जगतीपतेः पुनर्द्रक्ष्यामि मात्रा च पित्रा च सह सङ्गतः ततो रुचिरताम्राक्षः भुजम् उद्यम्य दक्षिणम् अश्रुपूर्णमुखः दीनः अब्रवीत् जानपदं जनम् अनुक्रोशः दया चैव यथार्हं मयि वः कृतः चिरं दुःखस्य पापीयः गम्यताम् अर्थसिद्धये ते अभिवाद्य महात्मानं कृत्वा चापि प्रदक्षिणं विलपन्तः नराः घोरं व्यतिष्ठं च क्वचित् तदा विलपतां तेषाम् आतृप्तानां च राघवः अचक्षुः विषयं प्रायात् यथा अर्कः क्षणदामुखे ततो धान्यधनोपेतान् दानशीलजनान् शिवान् अकुतश्चित् भयान् रम्यां चैत्ययूपसमावृतान् उद्यान आम्रवर्णोपेतान् सम्पन्नसलिलाशयान् तुष्टपुष्टजनाकीर्णान् गोकुल आकुलसेवितान् रक्षणीयान् नरेन्द्राणां ब्रह्मघोषाभिनादितान् रथेन पुरुषव्याघ्रः कोसलान् अत्यवर्तत मध्येन मुदितं स्वीतं रम्य उद्यानसमाकुलं राज्यं भोज्यं नरेन्द्राणां ययौ धृतिमतां वरः तत्र त्रिपदगां दिव्यां शीततोयाम् आशैवलाम् ददश राघवः गंगां रम्यां ऋषिनिषेविताम् आश्रमैः अविदूरस्थैः श्रीमद्भिः समलङ्कृतां काले अप्सरोभिः हृष्टाभिः सेवित अम्बोहृदां शिवां देवदानवगन्धर्वैः किन्नरैरुपशोभितां नागगन्धर्वपत्नीभिः सेवितां सततं शिवां देव आक्रीडशताकीर्णं देव उद्यानयुतां नदीं देवार्थम् आकाशगतां विख्यातां देवपद्मिनीं जल आघात अट्टहास उग्रां फेन निर्मलहासिनीं क्वचित् वेणीकृतजलां क्वचित् आवर्तशोभितां
क्वचित् स्तिमितगम्भीरां क्वचित् वेगसमाकुलां क्वचित् गम्भीरनिर्घोषां क्वचित् भैरवनिस्वनां देवसङ्ग आप्लुतजलां निर्मल उत्फलसङ्कुलां क्वचित् आभोगपुलिनां क्वचित् निर्मलबालुकां हंससारससङ्गुष्टां चक्रवाक उपशोभितां सदा मत्तैश्च विगगैः अभिपन्नाम् अनिन्दितां क्वचित् तीररुहैः वृक्षैः मालाभिरिव शोभितां क्वचित् फुल्ल उत्फलच्छन्नां क्वचित् पद्मवनाकुलां क्वचित् कुमुदखण्डैश्च कुड्मलैः उपशोभितां नानापुष्परजोद्वस्तां स मदाम् इव क्वचित् व्यपेतमलसङ्गातां मणिनिर्मलदर्शनां दिशागजैः वनगजैः मत्तैश्च वरवारणैः देवराज उपवाह्यैश्च सन्नादितवनान्तरां प्रमदामिव यत्नेन भूषितां भूषणोत्तमैः फलपुष्पैः किसलैः वृतां गुल्मैर्द्विजैः तथा विष्णुपादच्युतां दिव्याम् अपापां पापनाशिनीं शिंशुमारैश्च नक्रैश्च भुजङ्गैश्च समन्वितां शङ्करस्य जटाचूटात् भ्रष्टां सागरतेजसा समुद्रमहिषीं गङ्गां सारसक्रौञ्जनादिताम् आससाद महाबाहुः शृङ्गवेरपुरं प्रति ताम् ऊर्मिकलिल आवर्ताम् अन्ववेक्ष्य महारथः सुमन्त्रम् अब्रवीत् सूतम् इह एव अद्य वसामहे अविदूरात् अयं नद्याः बहुपुष्पप्रवालवान् महान् इंगुदीवृक्षः वसामः अत्रैव सारते प्रेक्षामि सरितां श्रेष्ठां सम्मान्य सलिलां शिवां देवमानवगन्धर्व मृगपन्नगपक्षिणां लक्ष्मणश्च सुमन्त्रश्च बाणमित्येव राघवम् उक्त्वा तम् इंगुदीवृक्षं तदा उपययतुः हयैः रामः अभियाय तं रम्यं वृक्षाम् इक्ष्वाकुनन्दनः रथात् अवतरत् तस्मात् सभार्यः सह लक्ष्मणः सुमन्त्रः अपि अवतीर्य अथ मोचयित्वा हयोत्तमान् वृक्षमूलगतं रामम् उपतस्ते कृत अञ्जलिः तत्र राजा गुहः नाम रामस्य आत्मसमः सखा निषादजात्यः बलवान् स्थपतिश्च इति विश्रुतः स श्रुत्वा पुरुषव्याघ्रं रामं विषयम् आगतं वृद्धैः परिवृतः अमात्यैः ज्ञातिभिश्च अप्युपागतः ततो निषाद अधिपतिं दृष्ट्वा दूरात् उपस्थितं सह सौमित्रिणा रामः समागच्छत् गुहेन सह तम् आर्तः सम्परिष्वज्य गुहः राघवमब्रवीत् यथा अयोध्या तथा इदं ते राम किं करवाणि ते ईदृशं हि महाबाहो कः प्राप्स्यसि अतिथिं प्रियं ततो गुणवत् अन्नादि अन्नाद्यम् उपादाय पृथक्विदम् अर्घ्यं च उपानयत् शीघ्रं वाक्यं च इद उवाचः स्वागतं ते महाबाहो तव इयम् अखिलामही वयं प्रेष्या भवान् भर्ता साधु राज्यं प्रसादिनः भक्ष्यं भोज्यं च पेयं च लेह्यं च एतदुपस्थितं शयनानि च मुख्यानि वाजिनां खादनं च ते गुहम् एवं ब्रुवाणं तु राघवः प्रत्युवाचः अर्चिताश्चैव हृष्टाश्च भवता सर्वदा वयं पद्भ्याम् अभिगमाच्चैव स्नेहसन्दर्शनेन च भुजाभ्यां साधुवृत्ताभ्यां पीडयन् वाक्यमब्रवीत् दिष्ट्या त्वां गुह पश्यामि हि अरोगं सखबान्धवैः अपि ते कुशलं राष्ट्रे मित्रेषु च वनेषु च यत्तु इदं भवता किञ्चित् प्रीत्या उपकल्पितं सर्वं तदनुजानामि न हि वर्ते प्रतिग्रहे कुशचीर अजिनधरं फलमूल अशनं च मां विद्धि प्रणिहितं धर्मे तापसं वनगोचरम् अश्वानां खादनेन अहम् अर्ति न अन्येन केनचित् एतावता अत्र भवता भविष्यामि सुपूजितः एते हि दयिता राज्ञः पितुर्दशरथस्य मे एतैः सुविहितैः अश्वैः भविष्यामि अहम् अर्चितः अश्वानां प्रतिपानां च खादनं चैव सो अन्वशात् गुहः तत्रैव पुरुषान् त्वरितं दीयताम् इति ततश्चीर उत्तरासङ्गः
सन्ध्याम् अन्वास्य पश्चिमां जलमेव आददे भोज्यं लक्ष्मणेन आकृतं स्वयं तस्य भूमौ शयानस्य पादौ प्रक्षाल्य लक्ष्मणः सभार्यस्य ततो अभ्येत्य तस्थौ वृक्षम् उपाश्रितः गुहो अपि सगसूतेन सौमित्रम् अनुभाषयन् अन्वजाग्रत ततो रामम् अप्रमत्तः धनुर्धरः तदा शयानस्य ततो यशस्विनः मनस्विनः दाशरथेः महात्मनः अदृष्टदुःखस्य सुकोचितस्य सा तदा व्यतीता सुचिरेण शर्वरी। इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 15 सर्गः। सीतारामाभ्यां